प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तो विनायकम् एकादशं गणपतिं द्वादशं तो गजाननं द्वादशे तानि नामानि त्रिसन्ध्याया पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्या ते लभते विद्या धनार्थे लभते धनम् पुत्रार्थे लभते पुत्रा मोक्षार्थे लभते गतिम् जपेत् गणपते स्तोत्रम् सर्वे मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।